अथ पञ्चचत्वारिंशोऽध्यायः। सिंहराशेः पूर्वफाल्गुनी-नक्षत्रस्य द्वितीयचरणम्। शिव उवाच। कर्णाटके देशे भो देवी काष्ठकारो वसत्पुरा, छिनत्ति सर्वकाष्ठानि व्ययं कुर्या दिने दिने। एको वै गोत्रजा कन्या तस्यां च मैथुनं कृताम्, ततो बहुगते काले तस्य मृत्युरभूत्पुरा। पश्चात् तस्य मृता नारी कुलटा व्यभिचारिणी यमदूतैर्महाघोरैः निक्षिप्तो नरकार्णवे। यमाज्ञया महादेवी भुक्त्वा नरकयातनां 60 वर्षसहस्राणि नरके पच्यते च सः। कुक्कुटत्वं ततो जातं चक्रवाकस्ततोऽभवत्, मानुषत्वं ततो जातं देशे पूज्यतमे तथा। शूद्रसेवारतो नित्यं शूद्रस्नेहेन यन्त्रितः, पितुर्मातुर्भवेद्वैरं महिष्याक्रयविक्रयी। पूर्वजन्मनि भो देवी वृक्षस्य छेदनं, तस्माद्रोगः समुत्पन्नः कटिशूलं निरन्तरं। गोत्रकन्याभिगमनं यत्कृतं पूर्वजन्मनि, तेन पापेन भो देवी पुत्रस्य मरणं भवेत्। गर्भस्रावी ततो भार्या काकवन्ध्या त्वमाप्नुयात्, बह्व्यः कन्यास्ततो जाताः कष्टं प्राप्नोत्यहर्निशम्। अतः शान्तिं प्रवक्ष्यामि पूर्वपापविशुद्धये, गृहवित्ताष्टमं भागं ब्राह्मणाय समर्पयेत्। गायत्री लक्षजाप्येन गोदानेन विशेषतः, वाटिकारोपणेनापि गृहदानेन वै शिवे। रोगाः सर्वे क्षयं यान्ति नात्र कार्या विचारणा, पूर्वजन्मं कृतं पापं क्षयं याति न संशयः। जायते बहवः पुत्राः शूरा कीर्तिविवर्धनाः, कन्यका नैव जायन्ते काकवन्ध्या तु शाम्यति। इति पञ्चचत्वारिंशोऽध्यायः।